प्रिय प्रेक्षकाः नमस्ते। सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। आगामिनि वर्षे सम्पत्स्यमान 2020 विश्वचषक क्रिकेट् क्रीडायाः संरम्भकः BCCI भारते 5 वेदिकाः प्रख्यापयामास। अहमदाबाद, दिल्ली, मुम्बै, चेन्नै, कल्कट्टा नगराणि एव चितानि सन्ति। अन्तिमस्पर्शाय विश्वस्य बृहत्तमे क्रीडाङ्गणे अहमदाबाद नरेन्द्रमोदी क्रीडाङ्गणे एव समभवेत्। फेब्रुवरी मार्च मासयोः मध्ये सम्पत्स्यमानस्पर्धायाः सम्पूर्णविवरणानि आगामिनि वारेषु आगमिष्यति। फेब्रुवरी मासस्य 7 दिने आरभ्य मार्च मासस्य 8 दिने अन्तिमस्पर्धा च भविष्यति। अतीतवर्षेषु नूतनपर्यालोचनायाम् आधुनिकक्रियायां च युवपरम्पराणां समीचीनरीत्या मनांसि आकर्ष्य भारतीयकार्याननिर्माता भवति महीन्द्रा संघः। BE6 HEV9E प्रभृतीनां वैद्युतवाहनानां सञ्चयदेशाः एकदिनान्तरे एव 30,000 आगताः इति महीन्द्रा संघः न्यवेदयत्। एतद् महीन्द्रा संघस्य कार्यानविपण्यां मेधावित्वं सूचयति च। केन्द्रेण परिपूर्णसमर्थनस्य पश्चात् नूतन 5 SUV वाहनानां निर्माणे व्यापृतः भवति महीन्द्रा संघः। धन्यवादः।